नमस्सर्वेभ्यः सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे ध्रुवाविधिः नाम 32तम अध्यायस्य चतुर्थभागं शृणुमः। पुनस्तु खञ्जकानां च सम्प्रवक्ष्यामि लक्षणम्। मोदकं खञ्जकं पूर्वं भाविकं मत्तचेष्टितम्। एतास्तिस्रः समाख्याताः खञ्जकानां तु जातयः। आद्यचतुर्थषष्टदशमं सषोडशमथान्त्यमेष च यदि द्वादशमेव यत्र चरणेषु सप्तदशकात् परं च विहितं। छन्दसि चेत्तथा गुरु भवेत् अथाकृतिगतं भवेत्तु सततम्। भद्रगमेव खञ्जकमिदं पुनश्च कथितं प्रमोदकमिदम्। माधवमासशोभितसमग्रके उपवने फुल्लकुसुमे नित्यप्रमत्तजुष्टबहुपक्षिसङ्घपरिखुष्टनादमुखरे फलितचूदषण्डसहकरा मञ्जरी विलोलनादपवने हिन्दति षट्पदानुगतमार्गकः परभृतो निविष्टवदनः। आद्यपञ्चमान्त्यसप्तमं स्यात् तृतीयमेव दीर्घकं यस्य पादयोगतो हि तत् भाविकं तु खञ्जकं तथा यथा जातिपुष्पपानमत्तश्चूतरेणुगुण्डिताङ्गः फुल्लपङ्कजोपशोभितः षट्पदो द्रुतं प्रधावितः। यदा तृतीयसप्तमं तदाद्यपञ्चमं लघु तदा तु मत्तचेष्टितं वदन्ति खञ्जकं बुधाः। प्रफुल्लपुष्पपादपं विषङ्गमोपशोभितं वनं प्रगीतषट्पदम् उपैत्येष कोकिलः। नर्कुडानां तु खञ्जानाम् एता वै मूलजातयः। आभ्यो विधिस्रताश्चान्या युग्मौजा विषमास्तता। चतुष्षष्टिर्ध्रुवाणां तु विज्ञेया मूलजातयः। समवृत्ताक्षरकृता अतोऽन्या विषमामताः। समवृत्ताच्युचायन्ते ध्रुवास्तिस्रस्तु नित्यशः। युग्मौजाश्चाभिमस्राश्च विषमार्थसमासमाः। सुप्रतिष्ठादिकानि स्युर्बृहत्यन्तानि यानि तु छन्दांसि तेषां मानेन त्रिस्राः कार्या ध्रुवा बुधेः। उष्णिगादीनि यानि स्युः शक्वर्यन्तानि चैव हि छन्दांसि तेषां मानेन चतुरस्रा ध्रुवा मता। त्रिष्टुपादीनि यानि स्युः उत्कृत्यन्तानि चैव हि छन्दांसि तेषां मानेन चतुरस्रा द्विपादिकाः इत्यन्ये। तत्रार्थविषमाणां तु षट्पञ्चाशेषते स्मृते। एतदेव परिमाणं विषमाणां प्रकीर्तितम्। समा ऊजाश्च जायन्ते ध्रुवा विषमपादिकाः। स्वेन नाम्ना तु नामानि तासां कार्याणि वृत्ततः। एवं तु जातयः प्रोक्ता नानावृत्तसमुद्भवाः। अत ऊर्ध्वं प्रवक्ष्यामि विकल्पान् पञ्चहेतुकान्। जातिस्थानं प्रकारश्च
प्रमाणं नाम चैव च ज्ञेयो ध्रुवाणां गानज्ञैर्विकल्पः पञ्चहेतुकः वृत्ताक्षरप्रमाणं हि जातिरित्यभिसंज्ञिता समार्थविषमाभिश्च प्रगारः परिकीर्तितः षट्कलाष्टकले चैव प्रमाणे द्विविधे स्मृते यथा गोत्रकुलाचारैर्नृणां नामाभिधीयते एतं नामाश्रयोपेतं ध्रुवाणामभिचेष्यते प्रवेशाक्षेपनिष्क्रामप्रासादिकमथान्तरं गानं पञ्चविधं विद्यात् ध्रुवायोगसमन्वितं नानारसार्थयुक्ता नृणा या गीयते प्रवेशेषु प्रावेशिकी तु नाम्ना विज्ञेया सा ध्रुवा तज्ञैः अङ्गान्ते निष्क्रमणे पात्राणां गीतये प्रयोगेषु निष्क्रामो भगतगुणा विद्यान्नैष्क्रामिकीं तां तु क्रममुल्लङ्घ्य विधिज्ञैः क्रियते यादृतलयेन नाद्यविधौ आक्षेपिकी ध्रुवासौ धृता स्थिता वापि विज्ञेया या चरसान्तरमुपगतमाक्षेपवशात् कृतं प्रसादयति रागप्रसादजननीं विद्यात् प्रासादिकीं तां तु विषण्णे मूर्छिते भ्रान्ते वस्त्राभरणसंयमे दोषप्रच्छादने या च गीयते सान्दरा ध्रुवा ध्रुवाणां चैव सर्वासां रसभावसमन्वितं यथा स्थानं प्रवक्ष्यामि यत्र गेयं प्रयत्नतः द्विविधं तु स्मृतं स्थानं परसंस्थात्मसंश्रयं यत्त्वाक्षेपसमायुक्तं तच्च मे सन्निबोधत बद्धे निरुद्धे पतिते व्याधिते मूर्छिते मृते अवकृष्टा ध्रुवा कार्या भावे च करुणाश्रये औत्सुक्ये ह्यवहिते च चिन्तायां परिदेविते श्रमे दैन्ये विषादे च स्थिता कार्या ध्रुवा बुधैः एतेष्वेव हि भावेषु करुणावेदितेषु च धृता ध्रुवा च कर्तव्या करुणे भावसंश्रया यत्र प्रत्यक्षजं दुःखं मृताभिहतदर्शनं स्थिता तत्र हि कर्तव्या करुणे तुरसे बुधैः उत्पातदर्शने चैव प्रहर्षेद्भुतदर्शने विषादे च प्रमादे च रोषे सत्त्वस्य दर्शने वीररौद्रभयाद्येषु प्रत्यक्षावेदितेषु च ध्रुवा द्रुतलया कार्या ह्यावेगे सम्भ्रमे तथा प्रसादयाचने चैव तथानुस्मरणे पुनः तथातिशयवाक्येषु तथा च नवसङ्गमे हर्षे च प्रार्थने चैव शृङ्गाराद्भुतदर्शने ध्रुवा प्रासादिकी कार्या तज्ञैर्मध्यलया श्रुता शरीरव्यसने रोषे पुनः सन्धानकर्मणि सानुबन्धा बुधे कार्या गीतज्ञैरन्तरा ध्रुवा अध्रुवास्तु प्रवेशास्युर्धावतोरुततस्तथा सम्भ्रमे प्रेषणे चैव ह्युत्पाते विस्मये तथा
एवमर्थविधिं ज्ञात्वा देशं कालं ऋतुं तथा प्रकृतिं भावलिङ्गं तु ततो युज्या ध्रुवा बुधैः शीर्षकाच्युद्धता चैव ह्यनुबद्धा विलम्बिता अड्डिता चावकृष्टा च षट्प्रकारा ध्रुवा स्मृता शिरस्थानीयमेतद्धि यस्मात् तस्मात् तु शीर्षका उद्धतादुद्धता यस्मात् तस्मात् ज्ञेया ध्रुवा बुधैः यतिं लयं वाद्यगतिं पदं वर्णान् स्वराक्षरम् अनुबध्नाति यत्रैवम् अनुबद्धा भवेत्तु सा आपीडितप्रवृत्तो यश्चतुर्थलयकारकः नाट्योपचारजनितः सोऽनुबन्धः प्रकीर्तितः नाट्ये त्वरितसञ्चारा नाट्यधर्ममनुव्रता सविलम्बितसञ्चारो भवेद्रुतविलम्बिता अड्डिता तुत्कटगुणा शृङ्गाररससम्भवा यस्मात् स्थाने प्रसन्नाच्च तस्माद्देवाड्डिता स्मृता अन्यभावेषु कृष्टा च कृष्टहेतुषु गीयते यस्मात् कारुण्यसंयुक्ता ह्यवकृष्टा भवेत्ततः या तु प्रावेशिकी दीप्ता सा कार्या तुद्धता नृणां या तु प्रासादिकी नाम स्त्रीणां कार्याड्डिता तु सा या स्थिता सावकृष्टा तु या द्रुता सा विलम्बिता यान्दरा सानुबद्धा च प्राक्प्रकारास्तु प्रवेशजाः शीर्षकाच्युद्धता चैव देवपार्थिवयोर्भवेत् दिव्यपार्थिववेश्यानां स्त्रीणां योज्या तथाट्टिता मध्यमानां प्रवेशेतु ज्ञेया द्रुतविलम्बिता नीचानां चैव कर्तव्ये नृणां ये खञ्जनर्कुटे खञ्जकानर्कुटं चैव स्थाने प्रासादिके तथा कस्माल्ललितभावत्वात् हास्यत् शृङ्गारयोर्यतः कुर्यां नीचे मृदे चैव त्वनुबन्धं लयाश्रयं स्त्रीणां राजन्यवैश्यानाम् अवकृष्टां तथैव च सन्निपातास्तु चत्वारः प्रावेशिक्या भवन्ति हि शेषा द्विसन्निपातास्तु शीर्षकाः षट्परा स्मृताः स्थितं चाप्यड्डितं चैव नीचानां न हि कारयेत् सर्वभावाश्रयगतैस्तेषां कार्यं तु नाटकं त्रयो भावा भवन्त्येषां हासशोकभयात्मकाः एवं भावान् विदित्वा तु ध्रुवा कार्या प्रयोक्तृभिः वस्तुप्रयोगं प्रकृतिं च स्वभावावृतुं वयः देशं कालमवस्थां तु ज्ञात्वा योज्या ध्रुवा बुधैः वस्तुद्देशसमुत्थं तु नागरारण्यसम्भवं प्रयोगश्चैव विज्ञेयो दिव्यमानुषसंश्रयः उत्तमाधममध्या तु त्रिविधा प्रकृतिर्मता रसभावो तु पूर्वोक्ता वृदुः कालभवस्तथा शिशुयौवनवृद्धत्वं वयश्चैव प्रकीर्तितं कक्ष्यादिग्भागजनितो देशस्तु द्विविधो मतः कालो रात्रिन्दिवकृतो
मासपक्षविनिर्मितः अवस्था चैव विज्ञेया सुखदुःखार्थसम्भवा स्थानान्येतानि तु बुधैर्नानावस्थानि नित्यशः प्रयोगे सम्प्रयोज्यानि रसभावौ समीक्ष्य च यानि वाक्यैस्तु न ब्रूयात् तानि गीतैरुपाहरेत् न तैरेव तु काव्यार्थैरन्यैरौपम्यसम्भवैः ध्रुवाणामाश्रयाः कार्या औपम्यगुणसम्भवाः उत्तमाधममध्यानां नृणां स्त्रीणामथापि च आदित्यसोमपवनादेव पार्थिवयोर्मताः दैत्यानां राक्षसानां च मेघपर्वतसागराः सिद्धगन्धर्वयक्षाणां ग्रहूडवृषभामताः तपस्थितानां सर्वेषां सूर्याग्निपवनामताः हव्यवाहस्तु विप्राणां ये चान्ये तपसि स्थिताः एतेषामेव यानार्यस्तासामौपम्यसंश्रयाः विद्युदुल्कार्कद्रश्म्याद्या दिव्यानामपि च स्मृताः देवानां तु प्रयोज्याये नृपाणामपि ते स्मृताः नागसिंहवृषार्थाश्च नैते दिव्येषु कीर्तिताः महिषारुरुषार्दूला क्रव्यान्ताः पशवश्च ये हिंस्रसत्त्वेषु ते कार्या यक्षराक्षसजातिषु उत्तमानां प्रयोक्तव्या नानारससमाश्रयाः मत्तमातङ्गसहिता राजहंसाश्च योक्तृभिः शिखिनः सारसाः क्रौञ्जाश्चक्राह्वाः कुमुदाकराः मध्यमानां प्रयोक्तव्याः औपम्यगुणसंश्रयाः कोकिलं षट्पदं ध्वाङ्क्षं कुररं कौशिकं बकं पारावतं सकादम्बम् अधमेषु प्रयोजयेत् एवमेषां प्रयुक्तानां श्रेयो यास्तु भवन्ति उत्तमाधममध्यानां तासां चैव निबोधत शर्वरी च सुधा ज्योत्स्ना नलिनी कलिनी नदी नृपस्त्रीणां भवन्त्येता औपम्यगुणसंश्रयाः दीर्घिका कुररीवल्ली सारसी शिखिनी मृगी मध्यमानां भवन्त्येता वेश्यास्त्रीणां च नित्यशः षट्पदीं कुररीं ध्वाङ्क्षीं परपुष्टां च योजयेत् अधमानां ध्रुवाह्येताः प्रयोक्तव्याः प्रयोक्तृभिः गत्यर्थोपमितायाश्च चलनार्था भवन्ति प्रावेशिक्या बुधैरेवं नैष्क्रामिक्यास्तथैव च प्रावेशिक्याश्रयायास्तु पूर्वाह्नार्थास्तु ताः स्मृताः नक्तन्दिवसमुद्धास्तु नैष्क्रामिक्य स्वकालजाः सौम्याः पूर्वाह्नकाले तु मध्याह्ने दीप्तिसंश्रयाः अपराह्ने तथा मध्याः सन्ध्यायां करुणाश्रयाः चलनार्थाश्च ये प्रोक्ता आक्षेपिक्या भवन्ति आक्षेपा एवमेव स्युर्धृतस्थितगतास्तथा रोषामर्षादिसम्भूताः शोकाद्भुतभयानकाः यद्द्रव्यं वसुधा संस्थं
हृदे दैवतमानुषात् तत्सर्वमुपनेयं तु गानयुक्तोपमाश्रय स्थावरैः स्थावरं कुर्यात् गद्यर्थैश्च पलाश्रयं सुखदुःखकृतैर्भावैरौपम्यगुणसंश्रयात् भूमिस्थवाजिकुञ्जर मृगपशुशिबिका विमानानां गतिविभ्रमं हि दृष्ट्वा कर्तव्या तु ध्रुवा तज्ञैः रथपत्रवाजिवारणविमानशिबिकास्थपक्ष्यानेषु द्रुतपदवर्णावर्णैः कर्तव्या तु ध्रुवा तज्ञैः ओजस्कृता तु सा वै गुरुवर्णा वृषगजेन्द्रसिंहेषु सारसवानरहंसे तथा मयूरे विधातव्या द्रुतगमने लघुवर्णा विलम्बितगतौ च दीर्घवर्णकृता एवं स्थितद्रुतानां ज्ञात्वा भावं ध्रुवाकार्या नास्ति किञ्चिदवृत्तं तु पादं गानसमाश्रयं तस्मात् गानमभिप्रेक्ष्य तद्वृत्तां योजयेत् ध्रुवां तस्माद् वाहनगत्यर्थैर्ध्रुवाकार्याक्षरैस्तथा अङ्गानां समता यत्र भाण्डवाद्ये करिष्यति यद्वृत्तो वाहनगतौ ध्रुवापादो विधीयते तद्वृत्तं तु भवेद्वाद्यम् अङ्गवाद्यसमं तथा पूर्वं गानं ततो वाद्यं ततो नृत्तं प्रयोजयेत् गीतवाद्याङ्गसंयोगः प्रयोग इति संज्ञितः हृदयस्थस्तु यो भावः सोऽङ्गाद्यभिनयैरथ निवृत्तङ्गुरसूजासु कार्यस्त्वभिनयात्मकः इति भारतीये नाट्यशास्त्रे ध्रुवाविधिः नाम 32 अध्यायस्य 5मः भागः समाप्तः। धन्यवादः।